I hope I am audible. In case there is an issue, please let me know in the chat. We will start with the prarthana. Vandetam madavaranendra vadanam madbhagadheya kritim shundadanda suchalanena jagatam mayantarayamayan vidravya pranati prasanna hridayo yonukta eva swayam rakshatyanvahamatmanoti virudam vaidyesha putrabhidham. नरावर्तनं कुर्मः। अथ उक्ता गुश्रीः विष्णुं वन्दे अथ अत्युक्ता गौस्त्री गोपस्त्रीभिः कृष्णो रेमे अथ मध्या मो नारी गोपानां नारीभिश्लिष्टो व्यात् कृष्णो वः रो मृगी सा मृगी लोचना राधिका श्रीपतेः अथ प्रतिष्ठा गौचेत् कन्या भास्वत् कन्या सैका धन्या यस्याः कूले कृष्णो खेलत् अथ सुप्रतिष्ठा गौगिति पंक्तिः कृष्णसनाथा तर्णक पंक्तिः यामुनकच्छे चारुचचार अथ गायत्री त्यौस्तस्तनुमध्या मूर्तिर्मुरशत्रोरत्यद्भुतरूपा आस्तां मम चित्ते नित्यं तनुमध्या शशिवदनान्यौ शशिवदनानां व्रजतरुणीनामधरसुधोर्मिं मधुरिपुरैच्छत् विद्युल्लेखामो महा गोपस्त्रीणां मुख्या विद्युल्लेखारूपा कालिंदी तीरे सारे मे श्रीकृष्णेन न श्रूयते वा? अग्रिमा वसुमती सौचेद्वसुमती राजीवनयना नूनं वसुमती रामा भवति सा नूनं वसुमती सौगः मदलेखा रंगे बाहुविरुग्णान् दन्तीन्द्रान् मदलेखा लग्ना भून्मुरशत्रु कस्तूरी रसचर्चा भौगिति चित्रपदागः यस्य मुखे प्रियवाणी चेतसि सज्जनता च चित्रपदापि च लक्ष्मीस्तं पुरुषं न जहाति मोमो गो विद्युन्माला वासो वल्ली विद्युन्माला बर्हश्रेणी शाक्रश्चापः यस्मिन् सस्तात् तापोच्छित्यै गोमध्यस्थ कृष्णाम्भोधः माणवकं भात्तलगाः चञ्चलचूडं चपलैर्वत्सकुलैः केलिपरं ध्याय सखे स्मेरमुखं नन्दसुतं माणवकम् मनौगौ हंसरुतमेतत् अभ्यागामि शशिलक्ष्मी मञ्जीरक्वणिततुल्यं तीरे राजति नदीनां रम्यं हंसरुतमेतत् ऋजौ समानिका गलौ च यस्य कृष्णपादपद्ममस्ति हृत्तडागसद्म धीसमानिका परेण नोचितात्र मत्सरेण प्रमाणिका जरौ लगौ पुनातु भक्तिरच्युता सदाच्युताङ्घ्रिपद्मयो श्रुतिस्मृति प्रमाणिका भवाम्बुराशितारिका श्लोके षष्ठं गुरुज्ञेयं सर्वत्र लघुपञ्चम द्विचतुष्पादयोर्ह्रस्वं सप्तमं दीर्घमन्ययोः वेदवेद्ये परे पुंसि जाते दशरथात्मजे वेदः प्राचेतसादासीत् साक्षात् रामायणात्मना रान्नसा विहहलमुखी गण्डयोरतिशयकृशं यन्मुखं प्रकटदशनम् आयतं कलहनिरतां तां स्त्रियं त्यजहलमुखीं भुजगशिशुभृता नौमहा इयमधिकतरं रम्या विकचकुवलयश्यामा रमयति हृदयं यूनां भुजगशिशुभृता नारी सौज्गौ शुद्धविराडिदं मतं विश्वं तिष्ठति कुक्षिकोटरे
वक्त्रे यस्य सरस्वती सदा अस्मद्वंश पितामहो गुरुः ब्रह्मा शुद्ध विराट् पुनातु नः मनौज्गौ चेति प्रणवनामकम् भक्ता ये शरणमुपागता तेषां नो चिकुरमपि प्रभुः छेत्तुम् कोऽपि जगति हे शिवे तेयं कीर्तिपणवनिस्वनः भौ सगयुक्तौ रुक्मवतीयं कायमनोवाक्यैः परिशुद्धैः यस्य सदा कंसद्विषि भक्तिः राज्यपदे हर्म्यादिरुदारा रुक्मवती विघ्नः खलु तस्य मत्ताज्ञेयामभसगयुक्ता पीत्वा मत्ता मधुमधुपाली कालिन्दीये तटवनकुञ्जे उद्दीव्यन्तीर्व्रजनरामाः कामासक्ता मधुजिति चक्रे नरजभैर्भवेन् मनोरमा तरणिजा तटे विहारिणी व्रजविलासिनी विलासतः मुररिपोस्तनुः पुनातु वः सुकृतशालिनां मनोरमा। क्षम्यतां, समस्या अस्ति वा? सर्वे क्लेशम् अनुभवन्ति वा? Voice is clear. त्यौजो गुरुणेयमुपस्थिता एषा जगदेकमनोहरा कन्या कनकोज्ज्वलदीधितिः लक्ष्मीरिव दानवसूदनं पुण्यैर्नरनाथमुपस्थिता स्यादिन्द्रवज्रा यदि तौ जगौगः गोष्ठे गिरिं सव्यकरेण धृत्वा रुष्टेन्द्रवज्राहति मुक्तवृष्टौ योगोकुलं गोपकुलं च सुस्थं चक्रे सनु रक्षतु चक्रपाणिः। उपेन्द्रवज्रा जतजास्ततो गौ स्मरातुरां दैवतवैद्यहृद्य त्वदङ्गसङ्गामृतमात्र साध्यां निवृत्तबाधां पुरुषेण राधाम् उपेन्द्रवज्रादपि दारुणोऽसि अनन्तरोदीरितलक्ष्मभाजौ पादौ यदीया उपजातयस्ताः प्रत्यर्थिभूतामपि तां समाधे शुश्रूषमाणां गिरिशोऽनुमेने विकारहेतौ सति विक्रियन्ते येषां न चेतांसि त एव धीराः न जलैर्गदिता सुमुखी तरणिसुता तटकुञ्जगृहे वदन विधुस्मितदीधितिभिः तिमिरमुदस्य मुखं सुमुखी हरिमवलोक्य चुचुम्बचिरं दोधकवृत्तमिदं भभभाद्गौ दोधकम् अर्थविरोधकमुग्रं स्त्रीचपलं युधिकातरचित्तं स्वार्थपरं मतिहीनममात्यं मुञ्चति यो नृपतिः स सुखी स्यात् शालिन्युक्तां तौ तगौ गोप्थिलोकैः एकं शास्त्रं देवकी पुत्रगीतम् एको देवो देवकी पुत्र एव एको मन्त्रस्तस्य नामानि यानि कर्माप्येकं तस्य देवस्य सेवा वातोर्मीयं कथिता भौतगौगः यात्युत्सेकं सपदि प्राप्य किञ्चित् स्याद्वा यस्याश्चपला चित्तवृत्तिः या दीर्घाङ्गी स्फुटशब्दाट्टहासा त्याज्या सा स्त्री त्रुतवातोर्मिमाला बाणरसैः स्याद्भतनगगैः श्रीः शोभनवर्णा सुविशदजातिः सुक्रमराजद्गुरुलघुयुक्ता सद्यति रम्या बुधहृदि छन्दो मौक्तिकमाला विलसति हृद्या भौन्लौगस्याद्भ्रमरविलसितम् मुग्धे मानं परिहरन चिरात् तारुण्यन्ते सफलयतु हरिः फुल्लावल्ली भ्रमरविलसिता भावे शोभां कलयति किमुताम्
रान्नराविह रथोद्धतालगौ चिन्तयामि हरिमेव सन्ततं मन्दमन्दहसिताननाम्बुजं नन्दगोपतनयं परात्परं नारदादिमुनिवृन्दवन्दितं स्वागतेति रणभाद्गुरुयुग्मम् रत्नभङ्गविमलैर्गुणतुङ्गैरर्थिनामभिमतार्पणसक्तैः स्वागताभिमुखनम्रशिरस्कैर्जीव्यते जगति साधुभिरेव ननसगगुरुरचिता वृन्ता द्विजगुरुपरिभवकारीयो नरपतिरतिधन लुब्धात्मा ध्रुवमिह निपतति पापोऽसौ फलमिह पवनः तं वृन्तात् ननरलगुरुभिश्च भद्रिका सकलदुरितनाशकारिणी मदभिलषितकामपूरिणी भगवति तव मूर्तिरेकिका मम मनसि सदास्तु भद्रिका श्येनिकारजौरलौ गुरुर्यदा क्रूरदृष्टिरायताग्रनासिका चञ्चला कठोरतीक्ष्णनादिनी युद्धकाङ्क्षिणी सदा मिषप्रिया श्येनिकेव सा विगर्हितानना उपस्थितमिदं सौताद्गकारौ जगज्जननि विद्वच्चित्तसंस्थे समग्रजडता नाशैकदक्षे सनाथय तव द्वारस्य मध्ये उपस्थितमपाङ्गालोकनेन चन्द्रवर्त्मनि गदन्तिरनभसैः चन्द्रवर्त्मनि विहितं घनतिमिरैराजवर्त्मरहितं जनगमनैर्दृष्टवर्त्म तदलङ्कुरु सरसे कुञ्जवर्त्मनि हरिस्तव कुतुकी जतौ तु वंशस्थमुदीरितं जरौ व्रजन्ति ते मूढधियः पराभवं भवन्ति मायाविषुये न मायिनः प्रविश्य हि घ्नन्ति शठास्तथा विधानसंवृताङ्गान् निशिता इवेशवः स्यादिन्द्रवंशात् ततजैरसंयुतैः गुरुवीतयो देव गुरुद्विजन्मनामुर्वीपतिः पालनमर्थलिप्सया तस्येन्द्रवंशेऽपि गृहीतजन्मनः सञ्जायते श्रीः प्रतिकूलवर्तिनी इह तोटकमम्बुधिसैः प्रथितं भवयेव भवानिति मे नितरां समजायत चेतसि कौतुकिता मम वारय मोहमहाजलधिं भव शङ्कर देशिक मे शरणम् द्रुतविलम्बितमाहनभौ भरौ निगमकल्पतरोर्गलितं फलं शुकमुखादमृतद्रवसंयुतं पिबत भागवतं रसमालयं मुहुरहो रसिका भुवि भावुकाः मुनिशरविरतिर्नौम्यौ पुटोऽयं न विचलति कथञ्चिन्न्यायमार्गाद्वसुनिशिथिलमुष्टिः पार्थिवो यः अमृतपुट इवासौ पुण्यकर्मा भवति जगति सेव्यः सर्वलोकैः प्रमुदितवदना भवेन्नौचरौ अतिसुरभिरभाजि पुष्पश्रियामतनुतरत एव सन्तानकः तरुणपरभृतस्वनं रागिणामतनुतरत एव सन्तानकः नयसहितौ न्यौ कुसुमविचित्रा विगलतमाला कुसुमविचित्रा सचरणलाक्षावलयसुलक्षा विरचितवेषं सुरतविशेषं कथयति शय्या कुसुमविचित्रा रसैर्जसजसा जलोद्धतगतिः यदीयहलतो विलोक्य विपदं कलिन्दतनया जलोद्धतगतिः विलासविपिनं विवेश सहसा करोतु कुशलं हलीस जगताम् चतुर्जगणं वद मौक्तिकदाम मया तव किञ्चिदकारि कदापि विलासिनि वाक्यमनुस्मरतोऽपि तथापि मनस्तव नाश्वसनाय व्रजामि कुतो भवतीमपहाय भुजङ्गप्रयातं भवेद्यैश्चतुर्भिः
सदा बालरूपापि विघ्नाद्रिहन्त्री महादन्ति वक्त्रापि पञ्चस्य मान्या विधीन्द्रादिमृग्या गणेशाभिधामे विधत्तां श्रियं कापि कल्याणमूर्तिः रैश्चतुर्भिर्युता स्रग्विणी सम्मता इन्द्रनीलोपलेनेव या निर्मिता शातकुम्भद्रवालङ्कृता शोभते नव्यमेघच्छविः पीतवासा हरेर्मूर्तिरास्तां जयायोरसि स्रग्विणी भुवि भवेन्न न भजरैः प्रियं वदा हसति तामरसनेत्र सारसारजनिवल्लभमुखालिकुन्तला स्मितवती पतिहितैकमानसा सुकृतिनो हि दयिता प्रियं वदा त्यौ मणिमालाच्छिन्ना गुहवक्त्रैः प्रह्वामरमोमौलौ रत्नोपलक्लृप्ते जातप्रतिबिम्बा शोणामणिमाला गोविंद पदाब्जे राजीनखराणामास्तां मम चित्ते ध्वान्तं शमयन्ति धीरैरभाणि ललितातभौजरौ सास्ते पुरत्रयमतीत्य सुन्दरी गीता ततस्त्रिपुरसुन्दरी इति लोकानतीत्य ललिता यतो हि सा भक्तैरभाणि ललिताभिधानतः प्रमिताक्षरा सजससैरुदिता परिशुद्धवाक्यरचनामतिशयं परिषिञ्चति श्रवणयोरमृतं प्रमिताक्षरापि विपुलार्थवती कविभारती हरति मे हृदयं ननभरसहिता महितोज्ज्वला अधिहृदयमनाहतसारसे तव पदमनुचिन्तयते हि यः भगवति ननु तस्य यशोध्वज स्फुरति च धिषणा स्फटिकोज्ज्वला पञ्चाश्वैश्छिन्ना वैश्वदेवी ममौयौ अर्चामन्येषां त्वं विहायामराणाम् अद्वैतेनैकं विष्णुमभ्यर्च्य भक्त्या तत्राशेषात्मन्यर्चिते भाविनीते भ्रातः सम्पन्नाराधना वैश्वदेवी अभ्यष्टाभिर्जलधरमालां स्मौ या भक्तानां कलितकलिदुरितोत्तप्तानां तापच्छेदे जलधरमाला नव्या भव्याकारा दिनकरपुत्री कूले केलीलोला हरितनुरव्यात्सावः इह नवमालिका न भजयै स्यात् धवलयशोंशुकेन परिवीता सकलजनानुराग घुसृणाक्ता दृढगुणबद्धकीर्तिकुसुमौघैः तव नवमालिकेव नृपलक्ष्मीः स्वरशरविरतिर्ननौरौ प्रभा पूर्वमेव दृष्टा सा एव प्रमुदितवदना भवति न जावथ मालतीजरौ इह कलयाच्युतकेलिकानन मधुररसौरभ सारलोलुपः कुसुमकृतस्मित चारु बिभ्रमामलिरपि चुम्बति मालतीम् अभिनवतामरसं न जजाद्यः अभिनवतामरसं कमलायाः करयुगवासमितं मृदुलायाः अहिपतितल्पगतं स्मरता तं मदयति कामकलाकलनार्थं तुरगरसयतिर्नौ ततौ गः क्षमा एषा अतिजगत्याम् अन्तर्भवति क्षमा इति वृत्तम् दृष्टमिति मन्ये अनिशमधिमनश्चित्कला चिन्तने स्वमपि परशिवं भावयन्मज्जति सरचयितुमलं भावनामात्रतो जगदिदमखिलं तत्पुरः काक्षमा म्नौज्रौगः त्रिदशयतिः प्रहर्षिणीयम् प्रहर्षिणी अपि दृष्टा
उत्तुङ्गस्तनकलशद्वयोन्नताङ्गी लोलाक्षी विपुलनितम्बशालिनी च बिम्बोष्ठी नववरमुष्टिमेयमध्या सा नारी भवति मनः प्रहर्षिणीति। तावत्पर्यन्तम् अस्माभिः दृष्टम्। अद्यतनीया भवति रुचिरा। बहु कालः पुनरावर्तने एव गतः। श्वः वयं पुनरावर्तनम् अकृत्वैव नूतने पाठे प्रवेशं कुर्मः। अद्यतनीयं वृत्तं रुचिरा इति अस्य नाम। चतुर्ग्रहैरतिरुचिरा जभश्चगाः चतुर्भिः ग्रहैः नवभिश्च यतिः भवति। अत्र जगण भगण सगण जगण युक्ता अन्ते एकश्च गुरुवर्णः भवति अस्याः चरणे। अभूनृपो विबुधसखः परन्तपः श्रुतान्वयो दशरथ इत्युदाहृतः गुणैर्वरं भुवनहितच्छलेन यं सनातनः पितरमुपागमत् स्वयम्। अभूनृपो विबुधसखः परन्तपः। अत्र मध्यगुरुः आदौ एकः जगणः अस्ति। ततः आदिगुरुः भः को वीबु। अत्र आदिः एव गुरुः अयं भगणः। ततः अन्तगुरुः सः ज भ स ज। पुनः चतुर्थः एकः जगणः परन्त इत्यत्र अयं संयुक्तपरत्वात् अयं गुरुः, तस्मात् गुरुमध्यः जः, अन्ते एकः गुरुः इति। एवं चत्वारो गणाः, अन्ते एकश्च वर्णः, सः गुरुः भवति अस्मिन् वृत्ते इति। वृत्तस्य नाम किं? रुचिरा इति वृत्तस्य नाम। अभूनृपो विबुधसखः परन्तपः श्रुतान्वयो दशरथ इत्युदाहृतः गुणैर्वरं भुवनहितच्छलेन यं सनातनः पितरमुपागमत् स्वयम्। अर्थः सनातनः स्वयं पितरम् उपागमत्। स्वयं यं सनातनः, सनातनः नाम पुराणपुरुषः। पुराणपुरुषः नाम अत्र परमात्मा भगवान् नारायणः स्वयं यं पितरम् उपागमत् नाम यः स्वयं यं पितृरूपेण यस्य वरणं कृतवान् सः कः, कीदृशं सः पितृरूपेण अवृणोत् इति चेत् तत्र अस्य वर्णनं दीयते। अभूत् नृपः, कश्चन नृपः पूर्वकाले अभूत्। सः कीदृशः? विबुधसखः। विबुधसखः नाम स्वयं देवानां मित्रम् एषः। देवाः अपि युद्धे तत्र इन्द्रः अपि दशरथमेव देवासुरयुद्धसमये दशरथम् आहूतवान्। तादृशः अयं विबुधसखः, देवसखः। ततः परन्तपः। परन्तपः नाम यः शत्रूणां भीतिं जनयति, तादृशः परान् शत्रून् यः तापयति तादृशः परन्तपः। श्रुत अन्वयः नाम यस्य अन्वयः नाम कुलं वंशः इत्यर्थः। यस्य कुलं बहुश्रुतं, श्रुतं नाम विख्यातं प्रसिद्धं, प्रसिद्धकुले उत्पन्नः, सूर्यस्य वंशे इक्ष्वाकोः वंशे जातः, तस्मात् अयं श्रुतान्वयः। अस्य अन्वयः बहुश्रुतः बहुविख्यातः आसीत्। तादृशः एषः नृपः। दशरथः इत्युदाहृतः, दशरथः इति तस्य नाम आसीत्। तादृशः गुणैः वरं भुवनहितच्छलेन, एषः गुणैः वरः आसीत् नाम श्रेष्ठः आसीत्। एतादृशं दशरथं पितृरूपेण
पितृरूपेण स्वयं जगन्नाथः सनातनः नारायणः भुवनहितव्याजेन भुवनहितच्छलेन स्वयं पितृरूपेण वरयामास इत्यर्थः। स्वयं पितृरूपेण अवृणोत्। अस्य पुत्ररूपेण मया जन्म प्राप्तव्यम् इत्याशया स्वयं अस्य पुत्ररूपेण जन्म लब्धुं स्वयं परमात्मा इष्टवान् इत्यर्थः। तस्मादेव भुवनहितच्छलेन यं पितरम् उपागमत् स्वयं सनातनः तादृशः एषः दशरथः इत्यस्य वर्णनं रुचिरायां कृतं। रुचिरा इति वृत्तस्य नाम। अभूनृपो विबुधसखः परन्तपश्रुतान्वयो दशरथ इत्युदाहृतः गुणैर्वरं भुवनहितच्छलेन यं सनातनः पितरमुपागमत् स्वयम्। अग्रिमम् अस्ति मत्तमयूरम्। अतिजगत्यां मत्तमयूरम् वेदैरन्ध्रैर्मुक्तौ यसगा मत्तमयूरम्। वेदैः रन्ध्रैः च यतिः भवति। वेदाः कति सन्ति? 4 वेदाः सन्ति। तस्मात् वेदशब्देन चतुस्सङ्ख्या गृह्यते। ततः रन्ध्रैः, रन्ध्रः, रन्ध्रः नाम होल् इत्यर्थः, द्वारम् इत्यर्थः। कति द्वाराणि सन्ति शरीरे? 9 द्वाराणि सन्ति। 9 द्वारे पुरे देहि, 9 द्वारपुरमेव इदं शरीरं खलु। तस्मात् रन्ध्र शब्देन 9 संख्या गृह्यते। तस्मात् वेदाः 4, रन्ध्राणि 9, रन्ध्राणि 9, क्षम्यताम्, अत्र टङ्कने दोषः कृतः। रन्ध्राणि 9, तेषु यतिः विरामो भवति अस्मिन् वृत्ते मत्तमयूरे। उदाहरणं पश्यामः। व्यूढोरस्कः, व्यूढोरस्कः, चतुर्णाम् अक्षराणाम् अनन्तरं विरामः। व्यूढोरस्कः सिंहसमाननतम, सिंहसमानानतमध्यः पीनस्कन्धः मांसलहस्तायतबाहुः कम्बुग्रीवः स्निग्धशरीरस्तनुलोमा भुङ्क्ते राज्यं मत्तमयूराकृतिनेत्रः। व्यूढोरस्कः सिंहसमानानतमध्यः। किं लक्षणं? मगणः तगणश्च तौ ततः यगणः सगणः अन्ते च एकः गुरुः इत्येव अत्र क्रमः। व्यूढोरस्कः सिंहसमानानतम एतावत्पर्यन्तं पश्यन्तु। 4 गणाः कथम् अत्र क्रमेण आयान्ति? व्यूढोर, अयं रेफः संयुक्तपरः, तस्मात् अयमपि गुरुः। व्यू इति दीर्घः, ढो इति दीर्घः, आदौ मगणः। ततः तगणः अन्तलघुः भवति। तगणः स्कः सिंह, अत्र तगणः। ततः यगणः आदिलघुः भवति। यः समाना, अत्र यगणः। अन्तगुरुः, अन्तगुरुः भवति सः। नतम यत्र सगणः। व्यूढो अत्रापि पश्यन्तु, सर्वत्र अन्वयः भवत्येव। पीनस्कन्धः मांसलहस्तायतबाहुः पीनस्क मगणः। धफ् मांस तगणः। लहस्ता यगणः। यतबा सगणः। सर्वत्र अन्वयः भवति। कः अर्थः अस्य? कस्यचित् राज्ञः वर्णनं क्रियते अत्र। कोऽपि मत्तमयूराकृतिनेत्रः राजा कोऽपि राज्यं भुङ्क्ते, सः राज्यं भुङ्क्ते। कीदृशः? व्यूढोरस्कः नाम विशालः यस्य, विशालं वक्षस्थलं यस्य, तादृशः व्यूढोरस्कः। सिंहसमानानतमध्यः, सिंहसमानः आनतमध्यः, तस्य मध्यभागः आनतः वर्तते, सः सिंहसमानश्च। सिंहसमानानतमध्यः पीनस्कन्धः मांसलहस्त,
मांसलः नाम फ्लेशी इत्यर्थः मांसयुक्तः हस्तौ यस्य मांसलौ सः मांसलहस्त आयतबाहुः यस्य बाहू दीर्घौ स्तः सः आयतबाहुः एवमेव कम्बुग्रीवः कम्बु नाम शङ्खः शङ्खग्रीवः कम्बुग्रीवः स्निग्धशरीरः तनुलोमा एतादृशलक्षणसम्पन्नः कश्चन मत्तमयूराकृतिनेत्रः राजा राज्यं भुङ्क्ते इति तस्य वर्णनं मत्तमयूरम् इति वृत्तस्य नामापि अत्र समीचीनतया निबद्धम्। अग्रिमं पश्यामः। मञ्जुभाषिणी सजसा जगौ भवति मञ्जुभाषिणी सजसा जगौ भवति मञ्जुभाषिणी। अत्र मञ्जुभाषिण्या पञ्चमाक्षरानन्तरं ततः पादस्य अन्ते च यतिः भवति। सजसा जगौ नाम अत्र के गणाः सन्ति चत्वारो गणाः के द्वौ सगणौ द्वौ जगणौ च भवन्ति अस्मिन् वृत्ते परन्तु कथं एते गणाः आयान्ति इति चेत् सगणानन्तरं जगणः जगणानन्तरं पुनः सगणः अन्ते एकः जगणः एवं रूपेण आयान्ति अन्ते एकश्च गुरुवर्णः। उदाहरणे समन्वयं कुर्मः। अमृतोर्मिशीतलकरेण लालयन् तनुकान्तिरोचित विलोचनो हरे नियतं कलानिधिरसीति वल्लवी मुदमच्युते व्यधितमञ्जुभाषिणी। अमृतोर्मिशीतलकरेण लालयन् अन्ते सर्वत्र गुरवः दृश्यन्ते एव। आदौ सगणः अमृतो अन्तगुरुः भवति सः अमृतो ऋमिशीत मध्यगुरुः भवति जगणः पुनः अन्ते गुरुः आयाति तस्मादयं सगणः। लकरे अन्तगुरुः सः मध्यगुरुः जः नलाल मध्यगुरुः जगणः। अमृतोर्मिशीतलकरेण लालयन् तनुकान्तिरोचित विलोचनो हरे नियतं कलानिधिरसीति वल्लवी मुदमच्युते व्यधितमञ्जुभाषिणी। कापि वल्लवी मञ्जुभाषिणी गोपस्त्री गोपी अच्युते मुदं व्यधित नाम अच्युते कृष्णे मुदम् आनन्दं व्यधित जनयामास। कथं नियतं कलानिधिः असि हे कृष्ण त्वं नियतं नाम निश्चयरूपेण निश्चयेन ध्रुवं त्वं चन्द्रमाः असि त्वं स्वयं चन्द्रः असि। कलानिधिः कः चन्द्रः त्वं निश्चयेन चन्द्रः एव असि इति कापि मञ्जुभाषिणी कापि वल्लवी गोपी अच्युते कृष्णे मुदं जनयामास आनन्दं जनयामास तम् आनन्दितवती। कथं मञ्जुभाषिणी सा स्ववचनैः कीदृशैः वचनैः मञ्जुभिः वचनैः नाम मधुरैः वचनैः कृष्णम् आनन्दितवती। कथं किमुक्तवती सा हे कृष्ण त्वम् अमृतोर्मि शीतलकरेण लालयन् त्वं स्वहस्तेन अस्मान् स्पृशसि। तव हस्तः तव करः कीदृशः इति चेत् अमृतोर्मि शीतलः वर्तते तव करः अमृतोर्मि शीतलकरः असि त्वं नाम अमृत ऊर्मि नाम किरणम् अमृतस्य किरणानि इव तव अमृतोर्मि शीतलकरः तव करः शीतलं वर्तते तव करः शीतलः अस्ति। अमृतस्य किरणानि यथा शीतलानि भवन्ति तथैव तव करस्पर्शेन वयमपि शीतलं शैत्यम् अनुभवामः। तस्मात् त्वम् अस्मान्
अमृतोर्मि शीतलकरेण लालयन् स्पृशन् हे हरे तनुकान्ति रोचित विलोचनः त्वं कीदृशः पुनः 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 त्वं अमृतोर्मि शीतलकरेण अस्मान् लालयन् तिष्ठसि पुनः तनुकान्ति कृष्णस्य तनुः नाम शरीरं तस्य कान्त्या रोचित विलोचनः कृष्णस्य तनुकान्तिं दृष्ट्वा सर्वेषां गोपीनां लोचनानि यानि सन्ति तानि सर्वाण्यपि रोचितानि नाम साभिलाषीकृतानि नाम कृष्णस्य तनुं दृष्ट्वा ते सर्वेपि तेषां सर्वेषां मनसि अपि कृष्णं प्रति अभिलाषः उत्पन्नः कामः उत्पन्नः तस्मात् तनुकान्त्या तासां लोचनानि रोचितानि साभिलाषीकृतानि त्वं तादृशः तनुकान्ति रोचित विलोचनः त्वं हे हरे तस्मात् चन्द्रः अपि अमृतोर्मि शीतलकरः वर्तते चन्द्रस्य किरणान्यपि अमृतोर्मि शीतलानि भवन्ति तस्मात् त्वं चन्द्रसदृशः पुनः चन्द्रः अपि स्वकान्त्या सर्वेषां लोचनानि रोचितानि करोति इत्यतः त्वं चन्द्रः अपि तनुकान्ति रोचित विलोचनः अमृतोर्मि शीतलकरः त्वमपि चन्द्रसदृशः अमृतोर्मि शीतलकरः तनुकान्ति रोचित विलोचनः इति कृष्णं प्रशंसति एतादृशैः मधुरवचनैः कृष्णम् आनन्दयति कापि वल्लवी कापि मञ्जुभाषिणी नियतं त्वं कलानिधिरसि हे कृष्ण इति सा वदति श्लोकस्य आशयः मञ्जुभाषिणी इति वृत्तस्य नामापि अत्र आगतं मञ्जुभाषिणी इति अस्य वृत्तस्य नाम अग्रिमं भवति चन्द्रिका इति वृत्तम् नन तत गुरुभिश्चन्द्रिकाश्वर्तुभिः नन तत गुरुभिश्चन्द्रिकाश्वर्तुभिः न तत गुरुभिः चत्वारो गणाः नगणद्वयं तगणद्वयञ्च अन्ते एकः गुरुः इति चन्द्रिकायाम् एवमेव क्रमः कुत्र विरामः भवति अश्व ऋतुभिः अश्वाः 7 ऋतवः च 6 भवन्ति खलु 6 ऋतवः सन्ति अश्वाः सूर्यस्य अश्वाः 7 प्रसिद्धाः तस्मात् सप्ताक्षराणाम् अनन्तरं पुनः षडक्षराणाम् अनन्तरं नाम पादस्य अन्ते यतिः उदाहरणे समन्वयं कुर्मः शरदमृतरुचश्चन्द्रिकाक्षालिते दिनकरतनयातीरदेशे हरिः विहरति रभसाद्वल्लवीभिः समं त्रिदिव युवतिभिः कोऽपि देवो यथा शरदमृतरुचश्चन्द्रिकाक्षालिते नन तत गुरुभिश्चन्द्रिका चतुर्भिः चन्द्रिकाश्वर्तुभिः शरदमृतरु आदौ यानि षडक्षराणि सन्ति सर्वाणि लघूनि दिनकरतन विहरति रभ त्रिदिव युवति सर्वाणि लघूनि तस्मात् आदौ नगणद्वयं भवति अस्मिन् वृत्ते शरदमृतरुचश्चन्द्रिकाक्षालिते तगणद्वयम् अन्तलघुः भवति तः च अयं गुरुः संयुक्तपरत्वात् अयमपि गुरुः संयुक्तपरत्वादेव अन्ते एकः लघुः काक्षालि अन्तलघुः तगणः नगणद्वयं तगणद्वयम् अन्ते एकः गुरुः अस्य कः अर्थः त्रिदिव युवतिभिः कोऽपि देवो यथा विहरति
यथा कोऽपि देवः त्रिदिव युवतिभिः अप्सरस्त्रीभिः त्रिदिवः नाम स्वर्गः स्वर्गस्त्रीभिः स्वर्गे काः स्त्रियः सन्ति अप्सरसः तत्र सन्ति खलु अप्सरस्त्रीभिः यथा कोऽपि देवः विहरति यथा कोऽपि देवः रमते तथैव दिनकरतनया तीरदेशे हरिः रमते हरिः विहरति दिनकरतनया यमुना तस्याः तीरदेशे कूलप्रदेशे कृष्णः रभसात् वल्लवीभिः समम् रभसात् नाम हर्षेण आनन्देन गोपीभिः साकं तैः सार्धं हरिः कृष्णः रमते कीदृशे यमुनातीरे शरदमृतरुचश्चन्द्रिका क्षालिते नाम शरदमृतरुचश्चन्द्रिका चन्द्रिका नाम चन्द्रस्य किरणानि यानि सन्ति चन्द्रिका कीदृशचन्द्रिका कीदृशानि किरणानि शरदमृतरुचः शरत्काले अमृतरुचः अमृततुल्यकान्तियुक्त अथवा अमृतवत् शीतलानि अमृतवत् स्वच्छानि यानि चन्द्रस्य किरणानि भवन्ति शरत्काले तादृश चन्द्रिका क्षालिते नाम निर्मलीकृते यमुनाकूले हरिः गोपीभिः सह रमते श्लोकस्य अर्थः सुलभः एव शरदमृतरुचश्चन्द्रिका क्षालिते दिनकरतनया तीरदेशे हरिः विहरति रभसाद्वल्लवीभिः समं त्रिदिव युवतिभिः कोऽपि देवो यथा अग्रिम असंबाधा क्षम्यताम् अत्र इदानीं वयम् अतिशक्वरी नाम अतिशक्वर्यां प्रविशामः एषा चतुर्दशाक्षरा वृत्तिः नाम प्रतिपादं 14 अक्षराणि भवन्ति एतावत् पर्यन्तम् अस्माभिः अतिजगती दृष्टा अतिजगत्यां प्रतिपादं 13 अक्षराणि भवन्ति इदानीं वयम् अतिशक्वरी क्षम्यतां शक्वर्याः अनन्तरम् अतिशक्वरी आयाति इदानीं शक्वर्यां प्रतिपादं 14 अक्षराणि भवन्ति तौन्सौगावक्षग्रहविरतिरसंबाधा तौन्सौगावक्षग्रहविरतिरसंबाधा असंबाधा कीदृशी एषा असंबाधा तौन्सौ नाम मगण तगण नगण सगण युक्ता एषा असंबाधा कुत्र यतिः भवति अक्षैः बाह्येन्द्रियैः पञ्चभिः ग्रहैः नवभिः च यतिः बाह्येन्द्रियाणि पञ्च इन्द्रियाणि प्रसिद्धानि अक्षशब्देन इन्द्रियाणि गृह्यन्ते ततः ग्रहाः प्रसिद्धाः नवग्रहाः तस्मात् नवशब्देन ग्रहाः गृह्यन्ते ग्रहशब्देन नवसंख्या गृह्यते क्षम्यताम् अत्र पश्यन्तु तौन्सौ इति 4 गणाः उदाहृताः तत्र गणाः उक्ताः खलु परन्तु अत्र 14 अक्षराणि सन्ति 4 गणेषु 12 अक्षराणि एव आयान्ति खलु इदानीं 2 वर्णौ शिष्येते गौ इत्यत्र अस्ति गौ अक्ष ग्रह विरति असंबाधा अत्र कथं सन्धिः कर्तव्यः तौन्सौ गौ
इति असम्बाधायाः लक्षणम्। असम्बाधायां कथं क्रमः भवति? तौ सौ गौ, अत्र गौ अक्ष इति सन्धिच्छेदः करणीयः। गौ इत्यनेन अन्ते गुरुद्वयं भवति इत्युच्यते। तस्मात् कः क्रमः? मगणः, तगणः, नगणः, सगणः, गुरुद्वयम् इत्येव क्रमः। ततः यतिः उच्यते। अक्षग्रह विरतिः नाम अक्षैः पंच इन्द्रियैः ग्रहैः च विरामः अत्र असम्बाधायां भवति इति अर्थः। इदानीम् उदाहरणं पश्यामः। भङ्क्त्वा दुर्गाणि द्रुमवनमखिलं छित्त्वा हत्वा तत्सैन्यं करितुरगबलं हृत्वा येनासम्बाधा स्थितिरजनिविपक्षाणां सर्वोर्वीनाथः स जयति नृपतिर्मुञ्जः। भङ्क्त्वा दुर्गाणि पञ्चाक्षराणाम् अनन्तरं विरामः। द्रुमवनमखिलं छित्त्वा हत्वा तत्सैन्यं विरामः करितुरगबलं हृत्वा येनासम्बाधा स्थितिरजनिविपक्षाणां सर्वोर्वीनाथः स जयति नृपतिर्मुञ्जः। मगणः भङ्क्त्वा दुर्गाणि द्रुम नौ मगणः किं लक्षणम् उक्तम्? तौ इति मगणतगणौ आदौ भवतः। मगणः ततः अन्तलघुः तगणः ततः नगणः वानाम इति नगणः। क्षम्यतां, दुर्गाणि तगणः नगणः, क्षम्यताम्, अत्र नगणः अस्ति मावन इति नगणः। मखिलम् इति मखिलम् अन्तगुरुः सः अत्र सगणः। मगणः अन्तलघुः तगणः सर्वलघुः नगणः अन्तगुरुः सगणः अन्ते गुरुद्वयं छित्त्वा इति गुरुद्वयम्। अत्र कः अर्थः श्लोकस्य? कोऽपि नृपतिः कोऽपि राजा आसीत्, तस्य नाम मुञ्जः इति नृपतेः नाम। सः सर्व उर्वीनाथः सकलभुवननाथः एषः मुञ्जः जयति इति तस्य प्रशंसा क्रियते। सः सर्वोर्वीनाथः नृपतिर्मुञ्जः जयति। सः कीदृशः? येन विपक्षाणाम् असम्बाधा स्थितिः अजनी। यः येन विपक्षाणां शत्रूणाम् असम्बाधा स्थितिः, येन असम्बाधा स्थितिः, असम्बाधा स्थितिः नाम भयंकरा स्थितिः, शत्रूणां स्थितिः येन भयंकरा अजनि। यः शत्रूणाम् एतादृशीं स्थितिं जनयामास तादृशः मुञ्जः जयति। कथम् एतादृशीं स्थितिं सः जनयामास? दुर्गाणि भङ्क्त्वा, तेषां दुर्गाणि भङ्क्त्वा द्रुमवनमखिलं छित्त्वा तत्सैन्यं हत्वा करितुरगबलं च हृत्वा। करितुरगबलं नाम तस्य सेनाबलं, हस्तिबलम्, अश्वबलं च हृत्वा नाशयित्वा विपक्षाणाम् असम्बाधा स्थितिः येन अजनि सः सर्वोर्वीनाथः मुञ्जो नाम नृपतिः जयति इति तस्य प्रशंसा। अग्रिमा अतिशत्वर्यामस्ति अपराजिता। ननरसलघुगैस्वरैरपराजिता। पुनः टङ्कने दोषः। अत्र स्वैरपराजिता इति न, स्वरैरपराजिता। ननरसलघुगैस्वरैरपराजिता। स्वरैः यतिः भवति नाम सप्ताक्षराणाम् अनन्तरं यतिः। सप्ताक्षराणाम् अनन्तरं नाम सप्ताक्षराणाम् अनन्तरं लघुविरामः, पुनः सप्ताक्षराणि
यदा भवन्ति चतुर्दशाक्षराणाम् अनन्तरं नाम पादस्य अन्ते यतिः भवति। के गणाः सन्ति? न न र स अन्ते एकः लघुः गुरुश्च, लघुगुरुः अन्ते, ततः पूर्वं नगणः नगणः, आदौ सर्वाणि षडक्षराणि लघूनि भवन्ति, ततः एकः रगणः आयाति, पुनः अन्ते अन्तः गणः, अन्तिमः गणः भवति सगणः। कथमिति उदाहरणे अन्वयं कुर्मः। फणिपतिवलयं जटामुकुटोज्ज्वलं मनसिजमथन त्रिशूलविभूषितं मनसिजमथनं, क्षम्यताम् बहवः दोषाः सन्ति अद्य टङ्कने, क्षम्यताम्, अहं शोधयित्वा अपलोड् करिष्यामि। मनसिजमथनं त्रिशूलविभूषितं स्मरसि यदि सखे शिवं शशिशेखरं भवति तव तनुः परैरपराजिता। फणिपतिवलयं, फणिपतिवल, फणिपतिवल, आदौ षडक्षराणि लघूनि, यं जटा मध्य लघुः रगणः, तस्मात् रगणः, मुकुटो अन्तगुरुः सः, ज्वलं लघुः, ततः अन्ते गुरुः। अत्र विरामः सप्ताक्षराणाम् अनन्तरं भवति, यतिः भवति। फणिपतिवलयं मनसिजमथनं स्मरसि यदि सखे भवति तव तनुः, सर्वत्र विरामो दीयते सप्ताक्षराणाम् अनन्तरं। बहु सुलभः श्लोकः। तव तनुः अपराजिता, तव तनुः परैः, परैः नाम शत्रुभिः अपराजिता भवति, हे सखे, तव तनुः, तव शरीरं, तनुः इति स्त्रीलिङ्गं पदं, तस्मादेव अपराजिता भवति इति विशेषणस्य अन्वयः भवति तत्र। तनुः अपराजिता तनुः भवति, तव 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 तनुः, तव तनुः इति कोऽपि मित्रं प्रति वदति, हे सखे कदा भवति तव तनुः अपराजिता? फणिपतिवलयं शशिशेखरं, शशिशेखरः परमशिवः, तादृशं शशिशेखरं यदा त्वं स्मरसि, यदि त्वं परमेश्वरं हृदि स्मरसि, मनसि स्मरसि, तदा तव तनुः अपराजिता भविष्यति। कीदृशः पुनः एषः शशिशेखरः? फणिपतिवलयः, फणिपतिः नाम सर्पः, भुजङ्गः, भुजङ्गः, भुजङ्गवलयः एषः, एवमेव जटामुकुटोज्ज्वलः, मनसिजमथनः, मनसिजः नाम मन्मथः, तस्य मथनः, तस्य मन्मथस्य मथनः एषः, तं मारितवान् खलु, तस्य कामदहनसमये सः तं भस्मीकृतवान् इति वयं जानीमः। मनसिजमथनः त्रिशूलविभूषितः, त्रिशूलेन भूषितः, तादृशं शशिशेखरं हे सखे त्वं यदा स्मरसि तदा तव तनुः परैः अपराजिता भविष्यति इति उपदेशः क्रियते। अपराजिता इति वृत्तस्य नामापि अत्र अस्ति। अग्रिमा अस्ति वसन्ततिलका, अतिशक्वर्यां बहु प्रसिद्धा एषा वसन्ततिलका एव। अन्यानि वृत्तानि तादृशानि प्रसिद्धानि न सन्ति, परन्तु वसन्ततिलका पुनः पुनः सर्वत्र साहित्ये श्रूयते, तस्मात् अस्याः वसन्ततिलकायाः अध्ययनं बहु मुख्यं भवति, अस्याः लक्षणं स्मर्यते चेत् समीचीनं भवति। उक्ता वसन्ततिलका तभजा जगौगः, उक्ता वसन्ततिलका तभजा जगौगः, अष्टाभिः षड्भिश्च अस्यां यतिः भवति। तभजा जगौगः, अन्ते गुरुद्वयं, ग ग इत्यनेन अन्ते गुरुद्वयं, आदौ तगणः, ततः भगणः, जगणद्वयञ्च, एवमेव वसन्ततिलकायां क्रमः। उदाहरणं पश्यामः। उद्धरिषिणी जनदृशां स्तनभारगुरुवि
नीलोत्पलद्युतिमलिम्लुचलोचना च सिंहोन्नतत्रिककटी कुटिलालकान्ता कान्ता वसन्ततिलका नृपवल्लभासौ उद्धर्षिणी जनदृशां स्तनभारगुरुवी उद्धर्षि तगणः अन्तलघुः नीजन आदिगुरुः भः नीजन दृशांस्त मध्यगुरुः जगणः न भार पुनः जगणः गुर्वी गुरुद्वयम् तभजाजगौगः वसन्ततिलका उद्धर्षिणी जनदृशां स्तनभारगुर्वी नीलोत्पलद्युतिमलिम्लुचलोचना च सिंहोन्नतत्रिककटी कुटिलालकान्ता कान्ता वसन्ततिलका नृपवल्लभासौ वसन्ततिलका नाम काचन नारी सा नृपवल्लभा असौ नृपवल्लभा नृपस्य प्रिया भामिनी अस्ति कान्ता कीदृशी सा तस्याः वर्णनं क्रियते उद्धर्षिणी जनदृशां जनानां नेत्राणि सः आह्लादयति उद्धर्षिणी जनदृशां स्तनभारगुरुवी तस्याः स्तनभार स्तनस्य स्तनयोः भारः तेन भारः यः अस्ति तेन सा गुरुवी स्तनभारगुरुवी नीलोत्पलद्युतिमलिम्लुचलोचना च सिंहोन्नतत्रिककटी कुटिलालकान्ता तस्य अलकः नाम केशभारः कुटिलानि अलकानि सन्ति तस्य इति तस्याः वसन्ततिलका इति तस्याश्चन नार्याः नृपवल्लभायाः नृपस्य पत्न्याः महिष्याः वर्णनमेव क्रियते अत्र वयं वसन्ततिलकायां प्रसिद्धमेकं श्लोकं पठिष्यामः वेङ्कटेश सुप्रभातम् अस्माभिः ज्ञायते एव सर्वे जानन्त्येव वेङ्कटेश सुप्रभातं तत्र बहवः श्लोकाः वसन्ततिलकायामेव सन्ति बहूनि पद्यानि वसन्ततिलकायां सन्ति उदाहरणार्थं मया स्वीकृतं वर्तते श्रीशेषशैलगरुडाचल वेङ्कटाद्रि नारायणाद्रि वृषभाद्रि वृषाद्रिमुख्याम् आख्यां त्वदीय वसतेरनिशं वदन्ति श्रीवेङ्कटाचलपते तव सुप्रभातम् सर्वैः श्रुतं स्यात् श्रीशेषशैलगरुडाचल वेङ्कटाद्रि पश्यन्तु आदौ तगणः श्रीशेषशैलग आदिगुरुः भः गरुडाच रगणः मध्यगुरुः क्षम्यतां मध्यगुरुः जगणः लवेङ्क मध्यगुरुः पुनः जगणः अन्ते जगणद्वयं ततः पूर्वं भगणः ततः पूर्वं तगणः तगण भगण जगण जगण गुरु गुरु एव अस्याः लक्षणं नारायणाद्रि वृषभाद्रि वृषाद्रिमुख्यां नाराय तगणः नाद्रि वृ भगणः शभाद्रि जगणः वृषाद्रि जगणः मुख्यां गुरुद्वयम् अत्र कुत्र यतिः अष्टाभिः षड्भिश्च यतिः अष्टाक्षराणाम् अनन्तरम् अत्र 1 2 3 4 5 6 7 8 श्रीशेषशैलगरुडाचल वेङ्कटाद्रि नारायणाद्रि वृषभा. Actually, you should have a yati here, but then anyway, the yati niyama, if you give us pause here, it will not sound good, right? 1 2 3 4 5 6 7 8, yeah, it doesn't sound good. But ideally, it would have been, so it is better to give a, I mean, the ideal composition would not have a sandhi here. Okay, so Shri Sheshashay Akhyam Tvadiya Vasatehe. This is okay. Anisham Vadanti Shri Venkatachalapate Tava Suprabhatam. Okay. So this is one popular example of Vasanta Tilaka. Sahitye
बहूनि उदाहरणानि सन्ति। तत्र तत्र अस्माभिः बहुत्र द्रष्टुं शक्यते वसन्ततिलकायाः उदाहरणानि। अद्य इदानीं समयः, तस्मात् वयम् अत्र समापयामः। प्रश्नाः सन्ति वा? चाट् मध्ये पश्यामि।